येन यः तत्र नॉमिनी इति देशभाषायाम् आङ्ग्लभाषायां तो यदि ऋणं क्रियते बैंक इत्यादिभ्यः तो तत्र प्रतिभुवः अपि अधमरणीयत्वं मन्यते। आपात वस्तुतः नास्ति अधमरणीयत्वं तु येन ऋणं स्वीकृतं तस्यैव भवति। तो तद्वत् एव कर्तृत्वम् आकाशादीनां प्राणाकाशादीनां जगत्कारणत्वं प्रतिभुवः अधमरणीयत्वादिवत् भवति। अत्र किं महाकमञ्जर्यां महापरिमले एवं लिखितं वर्तते। प्रतिभुवादमरण्यत्वादिवत् एतेषां भवति किं परमेश्वर इति तत्र अस्य युक्ति अतीव रमणीयं वर्तते। हिरण्यगर्भस्य जगत्कारणत्वं कथम्? इदानीं दृश्यते वा स्वामिचरणः? आमामां सम्यक् दृश्यते। हिरण्यगर्भस्य अस्य पूर्वं एका आसीत् भेदविभेदेशात् चान्यः अभेद भेदविभेदेशात् च तत्र हिरण्यगर्भस्य आदित्यमण्डलान्तर्वर्ती पुरुषः हिरण्यगर्भः तस्यैव जगत्कारणत्वं यद्वा तद्व्यतिरिक्तस्य कस्यचित् अन्यस्य जगत्कारणत्वं परमेश्वरस्य वा जगत्कारणत्वम् इति वीप्सायां परमेश्वरस्य एव जगत्कारणत्वम् और भङ्ग्या तदभेदेन हिरण्यगर्भस्य अपि जगत्कारणत्वम् इति साधितम् आसीत्। कदाचित् भवता स्मृतं स्यात्। जी स्वामिचरणः। तो सर्वज्ञत्वादि अत्र अत एव प्राणः आकाशस्थल्लिङ्गात् तदेव प्राणः इदं सूत्रद्वयम् अधिकरणद्वयार्थम्। अर्थात ये अधिकरणम् आकाशाधिकरण प्राणाधिकरण इति विभागः वर्तते। आकाशाधिकरणम् और अधिकरणद्वयम् अधिकरणद्वयार्थं सूत्राणां सूत्रयोः पृथक् पृथक् उल्लेखः वर्तते। तयोः उत्तराधिकरणं पूर्वाधिकरण न्यायातिदेशार्थम् अन्य उत्तराधिकरणस्य पूर्वाधिकरणस्य न्याय अतिदेशार्थम् अतः पूर्वपक्ष सिद्धान्तैः सिद्धान्तैकरूप्यात् ऐकरूप्यात् युगपद अधिकरणद्वयोपन्यासार्थं सूत्रद्वयं युगपद लिखितम्। यदि अधिकरणद्वयं तर्हि अधिकरणयोः तत्र सहैव युगपदेव उल्लेखः कथं भवति? तो तर्हि भवति यत् येषाम् अन्योन्य पूर्वाधिकरण न्याय अतिदेशार्थम् उत्तराधिकरणस्य उभयोः सह एव विचारः स्यात्। अतः पूर्वपक्षसिद्धान्तैकरूप्याद् युगपदधिकरणद्वयोपन्यासार्थं सूत्रद्वयं युगपत् लिखितं। तथैव विषयवाक्यद्वयम् अपि उदाहरति छान्दोग्य इति। श्रुति अनन्यथा सिद्धलिंगाभ्यां लिंगाभ्यां श्रुतिव्यतिरिक्तेभ्यः यत् यल्लिंगं न सिद्ध्यति तत् अन्यथा सिद्धलिंगाभ्यां लिंग अन्यथा सिद्धि अनन्यथा सिद्धिभ्यां वा लिंग व्यतिरिक्तेन अन्यथा सिद्धिः तस्य अन्यथा सिद्धिः अनन्यथा सिद्धिभ्यां वा पूर्वोत्तरपक्षकोटिद्वयम् इत्यभिप्रेत्य संशयं दर्शयति अत्र इति। इयमिह विषयशुद्धिः दाल्भ्य शालावत्य जैवलिभिः त्रिभिः आरब्धायां वादकथायां प्रथमं शालावत्य दाल्भ्ययोः प्रश्नोत्तरपरम्परा प्रसृता का साम्नो गतिः इति स्वर इति होवाच स्वरस्य का गतिरिति प्राण इति होवाच प्राणस्य का गतिरिति अन्नमिति होवाच अन्नस्य का गतिरिति आप इति होवाच अपां का गतिरिति असौ लोक इति होवाच अमुष्यलोकस्य का गतिरिति न स्वर्गं लोकम् अधिजयेत इति होवाच। एवं दार्भेन स्वर्गलोके सामगति परंपरा विश्रांति भूमित्वेन स्थापिते तस्य पक्षः शालावत्येन दूषितः अप्रतिष्ठितं वै किल ते दाल्भ्य सामा। यदि साम्नां किञ्चित् किञ्चित् स्थूलं क्रियताम् अक्षराणि सम्यक्
द्रष्टुं न शक्यन्ते। दाल्भ्यशालावत्य जेवलिभिः त्रिभिः वादकथा समारब्धा। तो सर्वादौ शालावत्य दाल्भयोः प्रश्नोत्तर परंपरायां का सामनो गतिरिति स्वर प्राणः और अन्नम और अन्न आप असौ लोकः अमुष्य लोकः स्वर्गलोक इत्यादि विधौ स्वर्गलोकम न स्वर्गम लोकम अतिनयेत इति होवाच। स्वर्गलोकाद् व्यतिरिक्तं साम्नां स्वर्गलोकाद् अधिकं साम्नां गतिः नास्ति इति केन उक्तं? दाल्भ्येन। शालावत्यः तं निवारितवान्। दूषितः शालावत्येन दूषितः अप्रतिष्ठितं वै किल ते दाल्भ्य साम। स्वर्गस्य मनुष्यकृत यज्ञाद्यधीनस्थितिकत्वात् सामगति परंपरा प्रतिष्ठा रूपे वस्तुनि न समापिते इति अप्रतिष्ठम साम स्याद इत्यर्थः। तो एवं दूषणम एवं दूषित स्वपक्षतया शिष्यभावं प्राप्तस्य दाल्भ्यः कस्य शालावत्यस्य शिष्योऽभूत्। प्रश्नद्वयम् उत्तरद्वयं च प्रकृतम् अमुष्य लोकस्य का गति अयं लोक इति होवाच। तो तत्र अत्र किं इतः परं साम्नां यावत् दाल्भ्येन ज्ञातं स्वर्गलोकस्य का गतिः स्वर्गलोके न स्वर्गं लोकम् अधिनयेदिति स्वर्गलोकपर्यन्तम् एव दाल्भ्येन ज्ञातम् आसीत्। ततः परं यदि शालावत्येन ज्ञाप्यते तो तर्हि दाल्भ्यः शालावत्यस्य शिष्यः स्यात्, उपसन्नः स्यात्। तद्वत् उपसन्नः नाम अस्मिन् शिष्यभावं दूषितस्वपक्षतया शिष्यभावं प्राप्तस्य दाल्भस्य शालावत्यस्य प्रश्नद्वयम् उत्तरद्वयं च प्रकृत्य अमुष्यलोकस्य का गतिरिति अयं लोक इति होवाच। अस्य लोकस्य का गति न प्रतिष्ठां लोकम् अनति अनति अतिनयेत। न प्रतिष्ठां लोकम् अतिनयेत। तो अयं लोक इति भूरिति वा अयं लोक भूलोक एव तेषां गतिः। तत्र न प्रतिष्ठां लोकम् अधिनयेत्। किञ्चित् उपरि सार्यनफ्। तस्य अयं वाक्यशेषः सर्वाणि वा हवायमानि भूतानि आकाशादेव शब्द तत्र अस्य बोधघातेन आकाशादेव समुत्पन्ना इति आकाशस्थले आकाशादेव समुत्पन्ना इत्यस्य अस्य रूपकं पुरा किम् आसीत् अस्य उपोद्घातः अत्र उपन्यस्तम् अप्पय्यदीक्षितेन। प्रतिष्ठां अस्य लोकस्य अयं लोक इति होवाच। अस्य लोकस्य का गतिरिति न प्रतिष्ठां लोकम् अतिनयेत् इति होवाच। तो तत्र शालावत्यस्य पक्षः जैवलिना दूषितः। जैवलिना यथा स्वर्ग इति स्वः इति पक्षः शालावत्येन दूषितः। शालावत्यस्य अयं लोकः इति गतिः और अयं लोकस्य का गति इति न प्रतिष्ठां लोकम् अतिनयेत् इति होवाच। तो शालावत्यस्य पक्षः जैवलिना दूषितः अंतवत् किलति शालावत्य सामा। तो यदि अयम् एव लोकः तव तर्हि तव साम्नां प्रतिष्ठा न सिद्ध्यति। तव साम्नां उदुगीथस्य किं भविष्यति? अंतवत्तः शान्तत्वं शान्तता स्यात्। अयं लोकः यदि साम्नां प्रतिष्ठा स्यात् चेत् तर्हि साम्नां शान्तत्वम् अंतवत् किलति शालावत्य साम इति। तो एवं शालावत्य मतम् अपि शालावत्य मतं जैवलिना दूष्यते।
एवं शालावत्यस्य सामगति परंपरा विश्रांति स्थानत्वेन स्वाभिमति पृथ्वी लोके अंतवत्वेन दूषितैः दूषिते तस्यापि कारणम् अनन्तं किंचिदसौ अनन्तं किंचिदसौ जैबलिर्जानाति तत्किम् इति जिज्ञासो शिष्यभावं प्राप्तः। तत्र प्रतिपदे तत्र शिष्यत्वम् उपसदनं भवति। उपसदनं विना न कस्मैचित् किमपि ज्ञापयेत् न पृष्टः कस्यचित् ब्रूयात् तो यदानीं पृच्छति तो तदानीम् उपसन्नः एव। तो तत्र जैवलिः जैवलिः ततः परं सम् अयं लोकः प्रत्यस्य लोकस्य का गति तं प्रति अस्य लोकस्य का गति इति प्रश्ने आकाश इति होवाच। यदि केवलम् आकाशस्थल्लिङ्गात् इति मात्रम् इत्यस्मादेव प्रकरणम् आरभ्यते तर्हि तु बहु विभ्रमः स्यात्। ये प्रकरणं कुतस्मात् समुत्पन्नम् इति आदौ ज्ञापनीयम् इति कृत्वा अप्पय्यदीक्षितारः शिवार्गमणिदीपिकाकारः सम्पूर्णम् अत्र शास्त्रार्थ प्रसङ्गम् उपस्थापयति। आकाश इति होवाच इति उत्तरं श्रूयते तस्य अयं वाक्यशेषः सर्पाणि हवा इमानि भूतानि आकाशादेव समुत्पद्यन्ते आकाशं प्रत्यस्तं यन्त्याकाशो हि आकाशो हि एभ्यो जायान् आकाशः परायणं य एष परो वरीयानुद्गीतः य एष परो वरीयानुद्गीतः स एषोऽनन्त इति। श्रवणं स्पष्टं भवति न वा शिवं मणिजी? जी स्वामी। तथा उशस्ति नाम कश्चित् ऋषिर् धनाशया राज्ञो यज्ञं गत्वा स्वस्य ज्ञानवैभवं प्रकटयन् प्रस्तोतारमुवाच प्रस्तोतर्या तथा एवं विधाः शास्त्रार्थः अन्यत्रापि वर्तते तस्मिन् उशस्तिरः वै चाक्रायणः मटची हतेषु पुरुषु अटिज्ञासः। तो एवं मटची किं भवति जानाति? न जानामि स्वामीचरण। मटची भवति ओलावृष्टि। अच्छा जी स्वामीचरण। ओला ओला निपातेन कुरुषु किं दौर्भिक्षं प्रसक्तम्। तो तत्र उशस्तिः चाक्रायणस्य पुत्रः उशस्तिः अटिक्या सद्यः उदूढया सह निवसति स्म। स धनेशया कस्यचित् राज्ञः यज्ञे सम्प्राप्तः। यज्ञं गत्वा स्वस्य ज्ञानवैभवं प्रकटयन् प्रस्तोत्तारम् उवाच। तो तत्र यज्ञादौ गत्वा राजानः भवन्ति गुणग्राहिणः। तो असौ अतिरिक्तं जानाति सर्वेभ्यः आमन्त्रितेभ्यः ऋत्विगादिभ्यः असौ जनः विशिष्टः यद्वा आत्मनः भौज्ञत्वज्ञापनाय उशस्तिः प्रस्तोतारं पृच्छति स्म। प्रस्तोतरी उवाच प्रस्तोतरी या देवता प्रस्ताव भक्तिम् अनुगता तां चेद विद्वान् मम विदुषः सन्निधौ प्रस्तोष्यति मूर्धा ते विपतिष्यति। ये प्रस्तोता किं भवति आदौ प्रस्तावः हिंकारः उद्गीतः ये साम्नां कति षड्विधः सामः भवति तेषु सर्वादौ प्रस्तावः भवति। प्रस्तावः जी जी स्वामीचरण। एवमेव उदातारं प्रतिहर्तारं चोवाच उद्गीत प्रतिहार भक्त्यनुगत देवतावेदनं विनोदगाने प्रतिहरणे च वपुटति। यदि प्रस्तावः तेन पृष्टः उशस्तिना हे प्रस्तोतरी प्रस्ताव भक्तिम् अनुगता यदि तत्र देवता का भवति यदि एवं अभिजानानः यदि प्रस्तोष्यति मूर्धा ते विपतिष्यति अर्थात तव महदवैगुण्यं भविष्यति। मूर्धा ते विपतिष्यति तत्र ये केवलं शप्तुम् एवं प्रयोजनं तद्भवति। कश्चित् शिरच्छेदनं न भवति। प्रस्तुतरी या देवता प्रस्ताव भक्तिम् अनुगताः
तम चेदविजाने ये प्रस्ताव पंचविध साम्नां प्रथमः यत् प्रस्तावः विद्यते तस्य देवता कः खलु इति का खलु इति अविजानन् यदि त्वया यदि प्रस्तुष्यति तव अनिष्टं भविष्यति एवमेव उदातारं प्रतिहर्तारं च उवाच। उद्गीत प्रतिहार भक्त्यनुगत देवता वेदनम बिना उदगाने प्रतिहरणे च वपो तव क्रियमाणे तयोर्मूर्धा विप्रतिष्यति। तो प्रतिहार प्रतिहर्तारम उद्गातारम ये अस्य साम्नाम तत्र भवति सामगायने एकः उद्गाता भवति प्रस्तुता भवति हिंकारः उद्गाता भवति प्रतिहर्ता भवति एवं साम साम गानं तत्र भवति साम साम गायनस्य भिन्नं भिन्नं तत्र उद्गाता प्रस्तोता प्रतिहर्ता सुब्रह्मण्य एते चत्वारः भवन्ति संख्या चतुर् पांच व पंचविधं व साम चतुर्विधं तत्र प्रकरणभेदेन बहुविधं वर्तते। उवाच उद्गीत प्रतिहर्ता तो आदौ प्रस्तोता द्वितीयः प्रतिहर्ता उद्गाता तृतीयः प्रतिहर्ता प्रतिहर्ता प्रतिहारः और चतुर्थः सुब्रह्मण्य सुब्रह्मण्य। अच्छा तो एवं ते विहिताः कर्म ऋत्विकाः भवन्ति संचरणः है जी। ऋत्विकानां यः गणः भवति संचरणः। अच्छा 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 येषाम् अविधानानि भवन्ति। जी जी संचरणः। तो प्रस्तुता उद्गाता प्रतिहर्ता सर्वे भी उषस्तिना भीषिता यदि तेषां देवतानां विषये तव देवतान् न जानाति देवान् न जानाति अविजानन् यदि येषु प्रस्तुता प्रतिहर्ता उद्गीत इत्यादिषु प्रतिहारादिषु प्रवृत्तः स्यात् चेत् तव अनिष्टं भविष्यति ते भीताः कर्मभ्यो विधेमुः। ततो यजमानेन अनुनीतो यावदेभ्यो धनं दद्याः तावदमह्यं दद्या इति यजमानं पृष्ट्वा तेन पृष्ठं सर्वेभ्यः सभासदेभ्यः येभ्यः न ज्ञायते शोभनं किन्तु त्वया तु ज्ञायते कि येभ्यः यत् किञ्चित् धनं दीयते तत्सर्वम् आहत्य मत्कृते दद्या चेत् तर्हि एवं ज्ञापयिष्यामि इति यजमानं पृष्ट्वा ततो लब्ध तावद् किं धनदानप्रतिश्रयण उपस्थितः उषस्तिः तदनन्तरं प्रस्तोत्रा प्रस्तावदेवतां पृष्टः प्राण इत्युपदिश्य तत्र प्राणः भवति प्रस्तावदेवता प्राणः और सर्वभूत संवेशन उद्गमनं मुक्त्वा सैषा देवता प्रस्ताव मंत्रायते इत्युपसंजहार। तथोद्गीत वद देवतां पृष्टः आदित्य इत्युपदिश्य उद्गातारं किमुक्तवान् आदित्य एव उद्गीतस्य उद्गाता अस्य उद्गीतस्य देवता आदित्यः सर्वाणि हवा इमानि भूतानि आदित्यं मुच्चैः सन्तं गायन्ति इति उक्त्वा तैषा देवोद्गीतं मनवायत्ते इति उपसंजहार। एवन्ये उषस्तिना ब्राह्मणारण्यकभागः अपि अधीतः तत्र ये उद्गातारः प्रस्तोतारः प्रवृतयः उपविष्टाः येभ्यः केवलं मन्त्रभागमात्रं ज्ञातम्। मन्त्रब्राह्मणयोः वेदनामधेयः इति इहापि सिद्ध्यते। तत् कथं भवति सैषा देवता प्रस्तावमनुवायते तत् उद्गीतदेवता आदित्यः इति कथं ज्ञायते तो तत्र श्रुतिवाक्यम् अपि उदाहृतं मनेन उषस्तिना सैषा देवता प्रस्तावमन्या अन्वायते तथोव उद्गात्रो उद्गीतवद एव तां पृष्ट आदित्योपदिश्य सर्वाणि हवा हिमानि भूतानि आदित्यं उच्चैः सन्तं गायन्ति सैषा देवता उद्गीतम् अनवायत्ते इति उपसंजहार। एवं प्रतिहार देवतां पृष्टो अन्नमित्युपदिश्य सर्वाणि हवा भूतानि अन्नमेव प्रतिहरमाणानि जीवन्ति इत्युक्त्वा सैषा देवता प्रतिहारमनवायत्ते इति उपसंजहार।
अत्र आकाशवाक्ये तावदित्थं पूर्वपक्षः। एतावता किं प्राणः न आकाशवाक्ये उपक्रमगताभ्यः उपक्रमगत अभ्यस्त आकाश श्रुतिफलात् भूताकाश एव अयम्। भूताकाशस्य स्वतः कार्यत्वात् परमकारणत्वं न सिद्ध्यति। वाक्यशेषगतं तु सर्वभूतकारणश्रवणं तत्रापि योजयितुं शक्यते। एवम् आकाशद्विधः प्राप्तः, एकस्तु भूताकाश कार्यरूपः, द्वितीयः भवति सर्वकारणत्वात्। तत्र आकाशस्य वायुवादिभूतकारणत्वात् आकाशस्य आकाशात् क्रमेण आत्मनः आकाशात् सम्भूतः, आकाशात् वायु, वायोरग्नि, अग्निराप पृथ्वी। एवं आकाशस्य वायोः कारणत्वात् वायुवादि सर्वभूतकारणत्वात् स्वस्मिन्नपि स्थूलसूक्ष्मरूपेण कार्यकारण भावासत्वात् च भूतशब्दस्य न हिंस्यात् सर्वभूतानि। तत्र भूतशब्दे अत्र विवादः। पंचमहाभूतानि वा पृथ्वी वायु आकाश अग्नि वायु आकाशादीनि वा यद्वा भूतानि इत्यनेन भूतशब्दस्य न हिंस्यात् सर्वभूतानि इति अत्रैव अन्नैव प्राणिनिकायपरत्वे तत्कारणत्वम् आकाशस्य न सम्भवति। अत्रैव वर्तते अन्नैव वा पाठः किं पीडीएफ मध्ये किं वर्तते? जी स्वामिचरणः। ये पीडीएफ शुद्धः पाठः अन्नैव अत्रैव वा? अत्रैव स्वामिचरणः। न हिंस्यात् सर्वभूतानि इत्यत्रैव अत्रैव प्राणिनिकायपरत्वे तत्कारणत्वम् आकाशस्य न सम्भवति। चेतनवर्ग अग्रे पठामि स्वामिचरणः। जी। चेतनवर्गं प्रति तस्याकारणत्वाद् इति चेत् सत्यं तस्य इह पंचमहाभूतपरत्वं भविष्यति। एवं अन्यथा सिद्धं लिंगं न उपक्रमगतायाः श्रुतेः बाधकम्। अनन्यथा सिद्धेन हि लिंगेन प्राक्पूर्वपक्षे लिंगबाधः उक्तः। ननु आकाश इति होवाच इत्यतः प्राक् अस्य लोकस्य का गतिरिति प्रश्नवाक्ये सर्वलोककारणत्वं श्रूयते। तत्र लोकशब्दो लोक्यत इति व्युत्पत्त्या प्राणिनिकायपरः। मा एवं तत्र अस्य लोकशब्दः सर्वलोककारणत्वं कस्य? ननु आकाश इति होवाच। ननु आकाश इति होवाच इत्यतः प्राक् अस्य लोकस्य का गति इति प्रश्नवाक्ये। ये प्रश्न कस्य आसीत्? जैवली शालावत्यस्य। यद् जैवलिना यत् दूषितं तत्र आसीत् लोक इति शब्दस्य अयं लोकः। तत्रैव लोक इति पदस्य भूतशब्दस्य प्राणिकायपरत्वम् और प्राणिकायपरत्वम् और तस्यैव किम् इह पंचमहाभूत परत्वं च भविष्यति। मैवम् इति ये को वर्तते मैवं तत्र अस्य लोकस्य इति शब्दः पृथ्वी लोकपर इति प्राक् प्रस्तावानुसारेण अवगमात्। न च पृथ्वीमात्रकारणत्वेन आशां प्रसिद्धतया प्रश्नवैयर्थ्याद् अस्य इति सर्वनामश्रुतेः बलीयस्त्वाच्च अयं प्रश्नः सर्वलोकगतिविषय एव इति वाच्यम्। भवन्मते भूत न हिंस्यात् सर्वभूतानां भूतानि इत्यत्र भूत इति शब्दस्य कः अर्थः श्रेष्ठतरः? प्राणिनिकायपरः पंचमहाभूतपरः वा? पंचमहाभूतपरः तु अत्र अस्य संगति यत्र न लगति। न लगति। पंचभूतानां हिंसां कः कुरु? कथं भवितुमर्हति? तो अत्र व्युत्पत्त्या लोक इति शब्दः अत्र लोक
लोक इति पदेन लोकस्य इति शब्दः न लोक इत्यस्य व्युत्पत्तिः किमासीत् लोकः लोकः न हिंसा सर्वदळ लोकः अनन्यथा सिद्धेन च लिंगेन पूर्वपक्षे लिंगबाधः उक्ता ननु आकाशेति प्राकुवाच तत्र लोकशब्दो लोक्यत इति व्युत्पत्त्या प्राणिनिकाय परः लोक्यत इति प्राणिनिकाय परः ये लोक धातुः किं भवति लोकः लोकशब्दः लोक्यत अस्माकं मतेषु ब्रह्मलोक इत्यस्य ज्ञानम् एव अर्थः कृतः बृहदारण्यके भगवता भाष्यकारेण लोक इत्यस्य ब्रह्मलोक इत्यस्य ब्रह्मज्ञानम् एव अर्थः कृतः अत्र लोक्यत इति व्युत्पत्त्या प्राणिनिकायपरः लोकः तो ये पूर्वपक्षः मैवं तत्र अस्य लोकस्य इति शब्दः पृथ्वीलोकपरः इति प्राक् प्रस्तावानुसारेण अवगमात् अग्रे पठ्यते जी अवगमात् न च पृथ्वी मात्र कारणत्वेन अवगमात् न च पृथ्वी मात्र कारणत्वेन आसां प्रसिद्धतया प्रश्नवैयर्थ्याद् अस्य इति सर्वनामश्रुतेः बलीयस्त्वाच्च अयं प्रश्नः सर्वलोकगतिविषय एव इति वाच्यम् अपां कारणस्य तेजसः प्रसिद्धत्वेपि अपां का गतिरिति प्रश्नदर्शनेन तद्वत् पृथ्वी कारणेऽपि प्रश्नोपपत्तेः अस्य लोकस्य का गति इति प्राग् दाल्भ्यकृतस्य प्रश्नस्य न प्रतिष्ठां लोकम् अतिनयेत् इति होवाच इति वर्णितोत्तरानुसारेण पृथ्वीमात्रकारणविषयत्वसम्प्रतिपत्तेश्च अन्तवत्वद् ऊषणम् अंतवत्तु अदूषणं मुक्तवतः अंतवत्वदूषणम् अच्छा अंतवत्वदूषणं किं तव साम अंतवत्तम एव तव साम ये दूषितम ये अंतिमेन किं जावलिना शालावत्यस्य मतम् अंतवत् किल ते शालावत्य साम तो अंतवत्य अंतवत्य इति स्थाने अंतवत्व इति दूषणं मुक्तं ये त्वत्वो कश्चित् तस्मिन् वार्तिकं लगति अंतवत्ते अंतवत्य अंतवती अंतवत्तु दूषणम् इदानीम् अंतवत्तु दूषणं स्पष्टम् जी अंतवत्तु दूषणं मुक्तवतः ते प्रसिद्ध विलक्षणम् अनन्तं प्रसिद्ध विलक्षणम् अनन्तं कारणम् अविमतं तत् किं प्रश्नोपपत्तेश्च तत् कारणं किम् ये तदैव ये प्राञ्चाः ऋषयः इदानीं तु सर्वो जनाः किं भवति कलौ वेदान्तिनः सर्वे फाल्गुनी बालका इव सर्वो जनाः वेदान्तशास्त्रप्रतिपादने सर्वे वाचाडा तदानीम् ओषधनं विना ये एकम् ओषधनं विना शिष्यत्वं यावत् न स्वीक्रियते तावत् कोऽपि किमपि न ज्ञापयते स्म जी स्वामी तो अनेन जावलिना तव साम अन्तवत्तं वर्तते तो अन्तवत्तु दूषणम् उक्तवतः ते प्रसिद्धविलक्षणम् अनन्तं कारणं विमतं तत् किम् इति प्रश्नोपपत्तेः तो ज्ञापयिष्यामि आदौ मम शिष्यः भव अस्येति पदस्य श्रुतित्वेपि सर्वनाम स्वाभाव्यात् यदैव विद्यया करोति इत्यत्र तद् वीर्यवत्तरं भवति इति अस्य वाक्यशेषः अनेन अपय्यदीक्षितेन उदाहरितम् न उदाहरितं केवलं अंशमात्रं वर्तते जी इत्यत्र विद्यया करोति इत्यत्र यत् पदस्यैव प्रकृतमात्रे संकुचितवृत्तत्वोपपत्तेश्च अथापि
कारणनिरूपणे तदसिद्धेः छत्रीवद जहल्लक्षणया तथापि भवता यदा पुङ्क्ति अग्रे सिद्धः भवति अथापि स्यात् अविदधत्ता मयस् अभिदत्तामयस् मयम् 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 अस्य शब्दः पृथिवीं तथापि अन्तवत्वद दोष दोषाप दोषाप अपनीशया अपन्वीषया प्रश्नप्रवृत्तिः पृथ्वी मात्र कारण निरूपणे तद असिद्धेः छत्रीवर्जः लक्षणया चेतना चेतनात्मक शकल कार्य पर इति मा एवं प्रश्नवाक्यस्य केवलं पृथ्वी कारण विषयत्वेपि अनन्ते सर्वकारणेपि पृथ्वी कारणसत्त्वेन उत्तरस्य अनंत सर्वकारण विषयता मात्रेण अंतवत्वदोषापनयन संभवेन तदर्थं प्रश्नवाक्ये लक्षणाकल्पनस्य अयुक्तत्वात्। ननु आकाशस्य पृथ्वीकारणत्वेन निरूपणे अन्तवत्वदोषो नापनीतः स्यात् इति चेत् तर्हि अनन्तत्वलिङ्गमेव पूर्वपक्षविरोध्याशङ्कनीयं न तु प्रश्नवाक्यास्पृष्टं सर्वलोकगतित्वम्। ध्वनि आयाति स्वामिचरण सर्वलोकगतित्वम् जी। ननु आकाशस्य पृथ्वी न सर्वलोकगतित्वम् ननु तथैवास्तु अनन्तत्वम् अनन्तवत्वदोषापनिनीशया अपननीशया विवक्षितम् परामृष्टं च बलवद आकाशश्रुतिबाधकं स्याद् इति चेन् मा एवं प्रतिष्ठात्ववद अनन्तत्वस्यापि अपेक्षितत्वोपपत्तेः। दाल्भ्याभिमत स्वर्गलोकोद्भावित प्रतिष्ठितत्वदोषापनिनीशया हि शालावत्येन स्वर्गलोकस्य गतित्वेन स्व उपन्यस्ते पृथ्वीलोके प्रतिष्ठात्वम् उपन्यस्तम् न च प्रतिष्ठात्वं निरपेक्षं ब्रह्मणः अन्यत्र संभवति सापेक्षं तु स्वर्गेऽपि अस्ति एव। तथापि केनचित् प्रकारेण स्वर्गापेक्षया पृथिव्याः प्रतिष्ठात्वातिशयं विवक्षितत्वाद् भावितदोषापनयः समर्थनीयः। ते स्वर्गादि लोक सामान्यात् इति स्वर्गलोके अस्य प्रतिष्ठात्वं भवति तो पृथ्वीलोके प्रतिष्ठात्वं यदि पृथ्वीलोके प्रतिष्ठात्वं अनेन उपन्यस्तं तर्हि स्वर्गलोके प्रतिष्ठात्वं कथं न स्यात् अत्र स्वर्गलोकस्यपि लोकत्वात् अत्र न च प्रतिष्ठात्वं निरपेक्षं ब्रह्मणो अन्यत्र संभवति। जी। सापेक्षं तु द्विप्रकारा प्रतिष्ठा समुत्पन्ना निरपेक्षा प्रतिष्ठा ब्रह्मणि एव और सापेक्षा प्रतिष्ठा स्वर्गेऽपि अस्ति एव। तो तथापि केनचित् प्रकारेण स्वर्गापेक्षया पृथिव्या प्रतिष्ठा अतिशयं विवक्षितो उद्भावितदोषापनयः समर्थनीयः। पृथिव्यां यत् प्रतिष्ठात्वं वर्तते तो तस्मिन् प्रतिष्ठात्वे कियत् वैशिष्ट्यं तत्र जाबाली और शालावती इत्यनयोः संवादे शालावत्याः अपास्तः पराजितः तो तत्र शालावत्य मतमपि समीचीनं तत्र स्वर्ग इति लोकसामान्यात् स्वर्गापेक्षया पृथिव्याः प्रतिष्ठात्वे कियदतिशयिता इति उद्भावितदोषापनयः समर्थनीयः एवम् अनन्तत्वेऽपि भविष्यति इति किम् अनुपपन्नम् प्रतिष्ठात्वातिशयिता सामान्ये और तत्र अनन्तत्वेऽपि तत् प्रतिष्ठा स्यात्। अनन्तत्वेऽपि यदा सान्तत्वदोषः अनेन दूषणं मुक्तम् एवम् अनन्तत्वदोषेऽपि तत्र प्रतिष्ठा इति प्रतिष्ठात्व लोकसामान्यात् यथा स्वर्गे तथैव पृथिव्यामपि तत्र सान्तत्वदोषः यथावत् वर्तते।
तो एवं अनन्तत्वेपि एवमेव दोषः भविष्यति। तत्र किमनुपपन्नं पृथिवी अपेक्षया अग्रे पठ्यते। जी स्वामिचरण। किम अनुपपन्नम पृथिव्यपेक्षया बहुकालावर्तिनी भूताकाशे ही अनंतत्वम उपचरितुम शक्यम कदापि न समाप्यते अस्य भोजनम इति बहुकालानुवर्तिनी भोजन इव समाप्तिराहित्यम्। अद अनन्त्यं तस्माद् अनन्तत्वलिङ्गं न बाधकम्। अनन्तत्वलिङ्गं त्रिप्रकारः भवति। अनन्तत्वं देशतः कालतः वस्तुतः। तत्र यादृशम् अनन्त्यं तत्र स्वर्गादि लोकादि सन्दर्भे अनन्त्यं देशतः भविष्यति, कालतः वा। जी स्वामिचरण। अनन्त्यं कालतः भविष्यति, देशतः वा। कालतः न, देशतः भविष्यति। देशतः अनन्त्यं भविष्यति। एवम् अनन्तत्वेपि भविष्यति इति पृथिवी अपेक्षा बहुकालवर्तिनी भूताकाशे अनन्तत्वमुपचरितुं शक्यं। तो कदापि न समाप्यते अस्य भोजनं। तत्र लोक तद् उदाहरितम् अस्य भोजनं कदापि न समाप्यते, अर्थात् बहुकालानुवर्तित्वं भोजनम् इव समाप्तिरार्थ। तो एवमेव ईदृशमेव आनन्त्यम् अत्र विवक्षितं स्यात् चेत् तो आनन्दलिङ्गस्य बाधकत्वं न भवति। तो ननु आकाशादि आचार्य अनन्तत्वलिङ्गं न बाधकम् इति पूर्वपक्षः। जी। ननु आकाशादेव उत्पद्यन्त इति अवधारणेन विवक्षितम्। सर्वभूतजनने कारणांतर नैरपेक्षं बाधकं स्यादिति चेन्न ब्रह्मणोऽपि आकाशवत् कालदृष्टादिकारणांतर सापेक्षत्वेन साम्यात् कथंचिद अवधारण समर्थनस्य भूताकाशेऽपि संभवात्। अनन्तलिङ्गस्य बाधकत्वं न भवति। शोभनम् अनन्तलिङ्गं नानन्तत्यं तस्य बाधकत्वं। किन्तु अत्र आकाशादेव सदुपद्यन्त इति अवधारणेन विवक्षितं। सर्वभूतजनने कारणान्तरनैरपेक्षेण आकाशस्यापि यत् कारणं तत् परमकारणं, तत् परमकारणं विहाय आकाशादेव सर्वाणि भूतानि समुत्पद्यन्त इति अवधारणेन सर्वभूतजनने कारणान्तर आकाशस्य कश्चित् कारणान्तरं नैरपेक्षेणैव आकाशात् सर्वाणि भूतानि समुत्पद्यन्त इति इत्यस्य तु बाधकत्वं बाधकलिङ्गं लिङ्गं बाधकं स्यात् इति चेत् न। सम्यक् यस्य अर्थः स्फुरति न वा भाव। अनन्तलिङ्गस्य बाधकत्वं नास्ति। तत्र कालसापेक्ष कालतः आनन्त्ये तत्र यथा वर्ति बहुकालानुवर्तिनी भोजन कदानीं समाप्यते भोजनम् अस्य इत्यस्मिन् वाक्ये बहुकालानुवर्तिनी भोजन इत्यादिवत् समाप्तिराहित्यम् अर्थात् आनन्त्यम्। जी। तस्मात् अत्र अनन्तत्वलिङ्गं बाधकं नास्ति। किन्तु ननु आकाशादेव समुत्पद्यन्त इत्यवधारणेन विवक्षितं पूर्व सर्वभूतजनने कारणान्तरनैरपेक्षं बाधकं स्यात् एव इत्यनेन अवधारणा वर्तते। आकाशाद् एव समुत्थित्वा एव इति पदेन सावधारणेन एवकारेण आकाशस्य कारणान्तरः निषिध्यते। कारणान्तरनिषेधः भवति आकाशस्य इति चेत् अत एव कारणान्तरनैरपेक्षं बाधकं स्यात् इति चेत् न भूत तत्र इति चेत् न ब्रह्मणो अपि आकाशवत् काल अदृष्टादिकारणान्तर सापेक्षत्वेन साम्यात् कथञ्चित् अवधारण समर्थनस्य भूताकाशेऽपि संभवात्। अभवात्। जी। ननु परोवरीयस्त्वं नाम परेभ्य उत्कृष्टेभ्यो अपि अतिशयेन श्रेष्ठ्यं तत् निरतिशय उत्कर्षरूपं स्वानुगुणफलप्रवणरूप तात्पर्यलिङ्गत्वाद् तात्पर्य लिंगवत्वाद आकाश कृत्यपेक्षया बलवत् इति चेन्न
परो वरीयशो हि लोकान् जयति परो वरीय एव ह्यस्मास् अस्मिन् लोके जीवनं भवति तथा आमुस्मिन् लोक इति फलवचनस्य ऐहिक आमुष्मिक जीवन साधारण सापेक्षोत्कर्ष विषयत्वेन निरतिशयोत्कर्ष विषयत्वाभावात् सापेक्षोत्कर्षस्य भूताकाशेऽपि संभवात् संभवात् भूताकाशेऽपि संभवात् ननु शङ्कां पठित्वा विरमिष्यामः। ननु तथापि असङ्कुचित सर्वभूतकारणत्वं ननु तथापि असंकुचित सर्वभूत कारणत्वं तथा भूत सर्वभूताधारत्वं सर्वतो जायास्त्वं परायणत्वं परो वरीयस्त्वं अनन्तत्वम् इत्येतानि लिङ्गानि च बहूनि ब्रह्मणि स्वारस्यवन्तीति बहुलिङ्गस्वारस्यानुग्रहार्थम् आकाशश्रुतेः एकस्याः बाधो युक्तः तजेदेकं कुलस्यार्थ इति भूयशां स्यात् स्वधर्मत्वम् इति च न्यायात् इति चेत् न। इदानीं पूर्वपक्षम् अनुद्य स्वारस्येण केवलं परोवरीयस्त्वम् एव अनन्तत्वम् एव ईदृशानि बहूनि लिङ्गानि ब्रह्मणि स्वारस्यवन्ति स्वरसतोऽपि तत्र केनापि स्वभावतः निसर्गतः एव ब्रह्मणि एतानि लिङ्गानि भवन्ति। जी बहुलिंग स्वारस्य अनुग्रहार्थम तो बहुलिंग स्वारस्य यदि लिंगानां बाहुल्यं जायते तो तत्र अनुग्रहार्थम एकेनैव श्रुतेः एकस्याः बाधो युक्तः आकाशभूते एकस्याः बाधो युक्तः तजेदेकं कुलस्याकम् इति न्यायेन तत्र लिंगानां बाहुल्ये सति एकं त्यजेत् सर्वे तत्र निरस्यन्ते इति भूयसां स्यात् स्वधर्मे अन्यानि रक्षन्ते भूयसां स्यात् स्वधर्मत्वम् इत्यन्यायात् चेत् न आत्मार्थे पृथिवी पृथिवीं त्यजेत् आत्मार्थे आत्मार्थं पृथ्वी त्यजेत्। तस्य पूर्वार्धः किं वर्तते? त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् पुनः अग्रे किं तृतीया पंक्ति किम् अस्ति न सुकृत् अच्छा आत्मार्थे पृथिवीं त्यजेत् ग्रामं जनपदस्यार्थे आत्मार्थे पृथ्वी जी इति द्रव्यसंस्कारविधेर द्रव्यत्वं तदर्थत्वादिति च ततोपि बलवता न्यायेन प्रधानविरोधिनां बहुनामपि गुणानामेव बाधनस्य उचितत्वात्। पुरा यत् बहूनि ब्रह्मणि स्वारस्यवन्तीनि बहूनि लिङ्गानि सन्ति स्वारस्य अनुग्रहार्थम् आकाशश्रुतेः एकस्याः बाधो युक्तः तत् निरस्तम् जी इति न्यायेन ततोपि बलवतः न्यायेन प्रधानविरोधिनां बहुनामपि गुणानामेव बाधनस्य उचितत्वम् जी किञ्चित् चन्द्रिका अवलोक्यते। जी स्वामी पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्वारनाद रुचिविसरलसद्बिन्दुवक्तो विमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशृण्डक्रियात् दन्द्यास्योऽयं हठात् वः प्रदहतु दुरितं शमयतु दुरितं शक्तिजन्मा गणेशः। स्यः वासनाचन विचित्रतापदम् ये वासनायाः एव जगद्वैचित्र्यं वैचित्र्यस्य हेतुत्वं वासनायाः न भवति। मनोमये वासनया शयानः किं वर्तते शाब्दस्य ब्रह्मण एष पन्थः वासना च न विचित्रतापदं तत्प्रसूत्वमिह केवलैव चेत् केवलं त्वया एव इच्छाशक्त्या एव स्पन्दितेन ये विश्वं षट्त्रिंशत्तत्त्वाकारं विश्वं स्फुरति तस्य विश्वस्य किं भवति ये स्फुरत्तावादे भगवत्याः स्पन्दितेन चित्शक्त्याः स्पन्दनेनैव विश्वस्य स्फुरणं भवति। तत् कथं भवति? कदम्बपूर्वकं न्यायेन तडित् इत्यादीनां गर्जनेन इदानीं तत्र कदम्बकलिका उत्पद्यते एवमेव तत्प्रसूतस्त्वमिह केवलैव चेत् तद् वासनादीनां पक्षः न सिद्ध्यति।
शक्ति लक्षण जगद्भृतोदरी, हे जगद्भृतोदरी ब्रह्मांड वासोदरी यस्य, तत् एक पुण्यानंदनाथ नटनानंदनाथ लिखति यथा भुक्तम कवलम, यथा भुक्तम कवलम जनः स्व उदरे पश्यति उदरस्थः भवति, मुखे न्यस्यते तदनन्तरं तस्य तत् भवति उदरस्थम्। एवमेव चर्वणानन्तरं भवति हठपाकः, हठपाकः और चर्वणानन्तरं भवति चर्वणानन्तरं भवति कवलीकारः, कवलीकरणं। तो तदनन्तरं यथा योगी सम्पूर्णं जगत्प्रपञ्चं स्वस्मिन् स्वाभ्यन्तरे अवलोकयति, एवमेव शक्तिलक्षणजगद्भृतु भगवती अपि तादृशी एव जगद्भृतोदरी ब्रह्माण्डभाण्डोदरी मानसेन्द्रियकवस्तु सुवसी, मानसानाम् ऐन्द्रियाणां मानसानां भवति, मनसा जन्यतानां तत्र किं भवति यत् स्वप्नादिविकल्पानां जननी और ऐन्द्रियक वस्तु विषेन्द्रिय सन्निकर्ष प्रतीति जन्या जन्यानां प्रतीतीनां प्रतीत्यानां वस्तूनामपि प्रसवितिरी जननी भवति एव। शक्तिलक्षण समनन्तरपद्ये मानसेन्द्रियक वस्तु सूरसी मानसानां वस्तूनाम् ऐन्द्रियका मनसि जासु बहिः प्रसरासु च, मनसि जानां वस्तूनामपि प्रसवित्री और बहिः बहिः यत् चक्षुरेन्द्रिय विषयताम् आपन्नस्य प्रमेयकूटौ अंतर्भूतानां घटपटादीनामपि जनयित्री अर्थात सु वस्तुषु रसी एतेषामपि वस्तूनां प्रसवित्री भवति एव इति चतुर्थपादेन बाभ्यन्तरबाह्याभ्यन्तर वस्तु प्रसूत्वं जगन्मातुरुक्तम्। त्वं प्रकाशय्यं ससृज्यस्ते, अत्र प्रकाशन समकालिकम् एव सृष्टिर्भवति। बौद्धादिभ्यः बौद्धानां मते तु भवति निर्दिष्ठानं, तत्र अधिष्ठानं न भवति। तो बौद्धानां यत् प्रत्ययः यत् बौद्ध बुद्धिसन्निविष्टः घटादीनाम् एव बहिस्थितानां बहिष्ठानां पृथुबुद्ध्याकार और परमाणु संघातादीनाम् आकृत्य यत् स्फुरणं भवति तद्भवति तच्च तस्यापि अपलापः बौद्धैः क्रियते। किन्तु अत्र त्वं प्रकाशयसि यं ससृज्यसि सत्यसङ्कल्पत्वात् परमेश्वरस्य तस्य इच्छाशक्त्या यत्किमपि सङ्कल्प्यते तत् सृष्टं भवति इत्यनेन पद्येन चितिशक्तिकर्तृका प्रकाशनरूपा वस्तु सृष्टिरुक्ता। तत्कथम् इति प्रकाशनक्रिया इति कर्तव्यताकाङ्क्षायां तदुपपादयितुम् सार्वकालिकमिदं जगत्त्वया कथं प्रसुप्तः सार्वकालिकमिदं जगत्त्वया भास्यते विधृतशब्दरूपया भास्यते विधृतशब्दरूपया आन्तरं जननि बुद्धिदर्पणे आन्तरजननि बुद्धिदर्प बाह्यमद्यतनमक्षरूपया बाह्यमद्यतनमक्षरूपया। अस्य तत्र वस्तुसृष्टिः और कालसृष्टिः सह भुवा। यतोहि यस्मिन् घटादिनिर्माणं कस्मिन् काले घटादिनिर्माणं घटादिनिर्माणे कस्मिन् काले निर्माणं कस्मिन् काले भवति इत्यपि ऊहनीयम्। क्षणपदस्य अध्याहारः भवति क्षणस्य अत्र अध्याहारः स्यात्। तो सार्वकालिकमिदं जगत्, इदं जगत् सार्वकालिकम्। अत्र क्वचित् एवं विधा विभ्रान्तिः शक्यते महाकवि वाक्येषु। सार्वकालिकं नाम
न कदाचिदनीदृशं जगत् एवं विध भ्रमः मा भूत् इति सार्वकालिकमिदं जगत् त्वया भास्यते तत्र भासमान विधृत शब्द रूपया विधृत विधृत वैखरी शब्द रूपया त्वया सार्वकालिकम इदं जगत भास्यते सार्वकालिकम जगत अर्थात त्रिकालातीता स्वयं भगवती वर्तते त्रिकालावच्छिन्न यत्किमपि त्रिकालावच्छिन्नं वर्तते तच्च त्वया भास्यते भूतं भवद् भविष्यति सर्वम् ओंकार एव यच्च अन्यत्र कालातीतं तदप्योंकार एव सार्वकालिकं त्रैकालिकं भूत भविष्यति वर्तमानकालिकं जगत् त्वया भास्यते तत्र अस्य स्वप्रकाशात्मिकायाः भगवत्याः स्वसंविदाकारायाः स्वप्रकाशमानत्वे सत्येव सर्वकालिकस्य त्रैकालिकस्य जगतः भवति भासनं भाष्यते विधृत शब्द रूपया तत्र शब्द रूपया त्वया भाष्यते वासना रूप पुत्तिदर्पणे स्थितमिदमान्तरं जगत् विधृत शब्द आन्तरं नाम वासना रूपेण भगवत्याः तत्र ब्रह्माण्ड बान्दोदर्याः दर्पणस्थानीयां बुद्धि इत्यादिषु तत्र नगरदर्पणवत् मुकुरनगरवत् मुकुरे यदा मुकुरे सम्पूर्णं नगरं मुकुरे समाविष्टं भवति तद्वत् बुद्धिदर्पणे स्थितम् इदम् आन्तरं जगत् विधृत शब्दया त्वया धार्यते शब्दरूपया विधृत वैखरी शब्दरूपया त्वया परमार्थतः परावाग्रूपया भाष्यते शास्त्रान्तरे तु परावाची भवति मयूराण्डरसंज्ञायेन पश्यन्त्यां तत्र भवति शिम्बीकोशन्यायेन प्रपञ्चस्य भगवत्याः पराम्बिकायाम् अवस्थितिः किन्तु अत्र वैखरी शब्दरूपया त्वया परमार्थता परावाग्रूपया भास्यते पारमार्थिकं रूपं तु परावाग् एव भवति तत् माहेश्वराभिनवगुप्तः कथयति कि वाक् वस्तुतः तु परावाग् अनुग्रहमयी एव पंचकृत्येषु अनुग्रहकृत्यस्य एव प्राधान्यं तत्र प्रतिपाद्यते यथा वेदान्तेषु भवति अध्यारोपापवादाभ्यां निष्प्रपञ्च प्रपञ्चते निष्प्रपञ्चे ब्रह्मणि आरोपितस्य प्रपञ्चस्य अपवादाय तस्मिन् किं प्रपञ्चते प्रपञ्चस्य प्रपञ्चते तस्मिन् यतो हि बाधसौकर्याय प्रपञ्चस्य यत् तस्मिन् आरोपः क्रियते तद्भवति अध्यारोपापवादन्यायः इहापि परमार्थतः त्वया परमार्थतः परावाग्रूपया तत्सर्वं भाष्यते विधृत वैखरी शब्दरूपया और शब्दस्य शब्दानां जननी त्वमत्र भुवने वाग्वादिनी इत्युच्यते तत्तः केशव वासव प्रभृतयोऽप्याविर्भवन्ति स्फुटम् शब्दस्य परोक्षापरोक्ष सार्वकालिक वस्तुनो वासनारूपेण बुद्धौ स्थितस्य परोक्षरूपेण बोधकत्वात् यहापि केचित् वंशेषु नसोऽस्ति प्रत्ययः लोके यः शब्दानुगमादृते इति पक्षः महाकविना समर्थितः अद्यतनं वर्तमानं बाह्यं तु अर्थरूपया इन्द्रियरूपया त्वया भास्यत त्वयि भास्यत त्वया भास्यत इति अस्य नास्ति बहुभेदः स्वाभ्यन्तरे स्वस्मिन् स्वात्मस्त्वभिक्तो कलयति धरणीमा शिवान्तं जगत्य आ शिवान्तं धरणीं शिवपर्यन्तं षट्त्रिंशत्तत्त्वात्मकं जगत् स्वस्मिन् मुकुरनगरवत् यथा दर्पणे दर्पणे दृश्यमान नगरी दर्पणे प्रतीयते एवं संपूर्णं विश्वप्रपञ्चं पराम्बिकायाः परमार्थतः भगवत्याः परावाचि संपूर्णं भासते अद्यतनं वर्तमानं बाह्यं पक्षरूपया इन्द्रियरूपया त्वया भास्यते इति सम्प्रति यावत् पुरुषस्य शान्तताख्या सप्तमी प्रान्तभूमिर्नोदेति ये शान्तता भवति शान्तः शान्तता भूमिः भवति मकार समय नादः कला शक्ति शांति इति सप्तमी भूमिका भवति भूमि सप्तमी प्रान्तभूमिरिदानीं नौदयति तावदेव द्वैतविमर्शः
तावदेव द्वैतविमर्शः उत्पन्नायां तस्यां भूमौ अद्वैतविमर्श इव इति आगम अविरुद्धं योगसम्मतं व्रतं दर्शयन् योग सम्मतं व्रतं दर्शयन् तो अत्र ये केचित् अत्र ये नोट् इति नामधेयः निर्मितं तत्र प्रथमम् आरभ्य पञ्चभूमिकापर्यन्तं किं भवति सम्भवचक्रम् षष्ठी भूमिका भवति उन्मनी और सप्तमी भवति प्रज्ञा भूमिका यद्वा शान्तता भूमिका शान्ततानां द्वैतस्योपशमः शिवः अद्वैतं दर्शितं येन अद्वैतं अमात्रो नन्दमात्रस्य द्वैतस्योपशमः शिवः इति कारिकायां वर्तते द्वैतस्योपशमः शिवः अद्वैतं दर्शितं येन समुनिर्नेतरो जनः तो यावत् पुरुषस्य शान्तताख्या सप्तमी भूमि न उदेति तावदेव द्वैतविमर्शः द्वैतविमर्शः अन्यथापि मायीये मले अस्तमिते यद्वा अपाकृते मायीये मले जनः तत्र भवति शुभवासना भवति अशुभवासना भवति स्वात्मने शिवा प्रकाशात्मना शिवरूपेण अवस्थितिः निस्तरङ्गतया अवस्थितिः विश्रान्तिः और अशुभ वासना भवति शिशिक्षोन्मेषः यद्वा बहिर्मुख प्रसरः तो एवं यावद् बहिर्मुख प्रसरः तावदेव द्वैतविमर्शः यदानीं सप्तमी भूमिका उदेति तावत् अद्वैतविमर्शः इति आगमशास्त्र आगम अविरुद्धम् आगमसम्मतं दुरागमानामपि बहुत्वात् नानात्वात् तत्र तत्तत्प्रस्थानभेदेन आगमिकानां शास्त्रभेदेन क्वचित् भिन्न तत्र प्रतिपादने भेदः वर्तते किन्तु आगम इति यावत् अंशे द्वैतविमर्शः समनी भूमिकायां द्वैतविमर्शः उन्मनी भूमिकायाम् अद्वैतविमर्शः इति यावत् सर्वत्र आगमिकैः तत्र स्वीक्रियते कण्ठीरवेण ऐकमत्येन स्वीक्रियते इत्यागमाविरुद्धं योगसम्मतं अर्थं प्रदर्शयत् योगशास्त्रेऽपि प्रज्ञारूपसप्तमभूमिकारूपतयाम् अम्बां स्तुति यावदम्ब पुरुषस्य शान्तता यावदम्ब पुरुषस्य शान्तता सप्तमी सकलभाववर्तिनः सप्तमी सकलभाववर्तिनः तावदद्वयविमर्शभिन्नता तावदद्वयविमर्शभिन्नता सार्वकालिकविमर्शभाविता सार्वकालिकविमर्शभाविता हे अम्ब पुरुषस्य साधकस्य त्वदुभावम् उपेयुषः तद्भावं त्वद्भावं प्रति पिपितुसोः साधकस्य पुरुषस्य यावत् शान्तता नाम सप्तमी भूमिः नैव न उदेति तावदेव द्वैत प्रपंचः ज्ञाते द्वैतं न विद्यते ज्ञानात्मिका शान्तता भूमिः भवति ज्ञानात्मिका और तदरहस्तनीयाः भूमिका भवति द्वैतात्मिका तत्र गुरुशिष्यादि भेदः वर्तते तावद् अद्वय विमर्श भिन्नता सार्वकालिक विमर्श भाविता सप्तमी भूमिकां तस्य एको वर्तते योगदर्शने तस्य सप्तधा प्रान्त भूमिः प्रज्ञा सप्तधा भूमिः भवति सप्तधा भूमिः प्रज्ञा प्रज्ञा भूमौ प्रवेशः भवति शान्तता नाम भूमौ प्रवेशे सति द्वैतभावः विद्यते एवं सकलभाववर्तिनो व्यापकत्वात् सकलपदार्थान्तरवस्थितस्य पुरुषस्य यावत् सप्तमी भूमिः शान्तताख्या उत्पद्यते तावदेव सार्वकालिकेन द्वैतविमर्शेन भाविता सम्पादिता अद्वैतविमर्शभिन्नता अद्वैतविमर्शभिन्नरूपा भवति अस्य अर्थः किम् यावत् सप्तमी भूमिका न उदेति तावदेव अद्वैतविमर्श भिन्नता न भवति सप्तम्यां तु शान्तताख्यां भूमौ अद्वैतविमर्श एव पुरुषः सप्तभूमय अद्वैतविमर्शरूप एव पुरुषः अस्याप्यर्थः स्वप्रकाशात्मना स्वसंविदाकारतया अवस्थितिरेव भवति यदि पुरुषः शान्तताख्यां भूमौ प्रविष्टः पुरुषः स्वव्यतिरिक्तं कस्मैचित्
न परिकल्प्य सोऽहमस्मि इत्यादिकं चिन्तयेत तन्न भवति अद्वैतविमर्शः। येन दृष्टं परं ब्रह्म सोऽहमस्मि इति चिन्तयेत् निश्चिन्तः किं चिन्तयेत् द्वितीयं यो न पश्यति। अद्वैतविमर्शो एव पुरुषः सप्तभूमयस्तु तस्य सप्तधा प्रान्तभूमि प्रज्ञा इति सूत्रे साधनपादे योगदर्शने तद्भाष्यवैशारद्यादौ उपवर्णिताः सप्तभूमिकायाः प्रज्ञारूपाया शक्तिरूपत्वं तु शक्तिरूपवृत्तिपञ्चकान्तर्गते गतत्वेन बोध्यम्। सप्तमभूमिकायां शक्तिरूपत्वं शक्तिरूपवृत्तिपञ्चकान्त अत्र वृत्तिपञ्चकं शक्तिरूपेणैव तत्र उह्यते। तो शक्तिपञ्चकं पञ्चवृत्तयः प्रथमाम् आरभ्य प्रथमा किं वदे प्रमाण प्रमेय विकल्प प्रमाण प्रमेय प्रमाण विकल्प विपर्यय निद्रा स्मृति इति शक्तिचक्रं भवति पञ्चमः शक्तिपञ्चकम्। तदनन्तरम् एभ्यः अतीता उन्मनी भवति ततोऽपि अतीता भवति किं शाम्भवी शान्तता शान्तता। तो शांतता मन्ये शांतता भूमिकायां प्रविष्टा योगिनः प्रज्ञा भूमि भवति प्रज्ञा ततः पुनः वित्थानं न भवति। सप्तमी प्रज्ञा भूमिः भवति शांतता इत्यस्य अर्थः। ये केनचित् विदुषा अस्य अध्ययनावसरे अस्य टिप्पणं लिखितम्। शक्तिरूपवृत्तिपञ्चकान्तर्गतत्वेन बोध्यम्। अथ इदानीं चिज्जडयोर्व्युत्थाने सहोपलभ्यमानयोः समाधौ वृत्तिनिरोधेन जडाकृतिनिराकृतौ सत्यां स्वतः सकृद्विवहता या चितिः सा मातुः परमं स्वरूपम् इति निर्विशेष स्वरूपप्रदर्शनमुखेन मातरं स्तौति। उपरि चिज्जडयोर्व्युत्थाने सा उपलभ्यमानयोः समाधौ तत्र चिज्जडयोः इत्यपि अत्र चिज्जड इत्यस्य अर्थः किम्? ये पृथिव्यादीनां जडत्वं पृथिव्यादीनां गुणानां चैतन्यत्वं यद्वा पृथिव्यादि स्मृत्यादिवृत्तीनां चैतन्यत्वं चिदात्मकत्वं और येषां पृथिव्यादि येषां भूमिरापो अनलवायु इति सम्बन्धात् येषामेव जाड्यं। तो वयोः व्युत्थाने सा उपलभ्यमानयोः समाधौ येषां व्युत्थाने सह उपलभ्यमानयोः समाधौ वृत्तिनिरोधेन जडाकृतिः निराकृतौ सत्यां स्वतः सकृद्विभाता या चितिः सा मातुः परमस्वरूपं स्वतः सकृद्विभाता इत्यनी निमिखदा। तत्र पावनोऽस्मिन् उपनिषदि तल्वकारोपनिषदि इत्यनी निमिषत् आ सकृद्विभातो यमात्मा। तो जडाकृति निराकृतौ सत्यं स्वतस्य कृतिभाता या चितिः सा मातुः परमं स्वरूपं सा चितिः मातुः परमं स्वरूपम् इति निर्विशेषस्वरूपं प्रदर्शनमुखेन भगवत्याः निर्विशेषस्वरूपं यत् एतावता किमपि सविशेषतां कश्चित् कश्चित् कमपि अवलम्बनपूर्वकम् एव विशेषणालि अवलम्बनपूर्वकम् एव मातुः निरूपण मातरं निरूपयन् स्तूयते स्म। एतावता इतः परं निर्विशेषस्वरूपप्रदर्शनमुखेन मातुः स्तवनं क्रियते। अम्ब तज्जडमुशन्ति भेदिभिः तज्जडमुशन्ति भेदिभिः यद्गुणैः स्फुरदपो यदे क्रमात् यद्गुणैः स्फुरदपोह्यते क्रमात् चित्तदाकृतिनिराकृतिः स्वतो चित्तदाकृतिनिराकृतिः स्वतो भाति या सकृदसौ त्वमेव सा। भाति या सकृदसौ त्वमेव सा। या चित् तदाकृतिनिराकृतिः आकृतीनां निराकृतिः भूता। जाति क्रिया जाति आकृति और येषां निराकरणे निराकरणानन्तरं या स्वतः वहति स्वसंविदाकारतया या चित्शक्तिः भाति तत्र चित्शक्तिः स्वयं भाति। तर्हि उपनिषत्सु इत्यनी निमिषदा इति सकृद्विभातो यमात्मा
इत्यादि वचोभिः उपनिषत्सु भगवत्याः और सर्वात्मभूतायाः संवित् चित्शक्त्याः संविदात्मिकायाः भानम एवं निरूपितम्। स्वतो भाति या सकृत सकृत भाति असौ त्वमेव सा इत्येव भगवत्याः पारमार्थिकं रूपं वर्तते इति सकृतिविभाषो अस्य व्याख्यानम् अस्य विचारः टीका व्याख्याया विचारः श्वः भविष्यति। अस्य केवलं पदसङ्गतिः एवं भवति। हे अम्ब जडं तज्जडं भेदिभिः यद् गुणैः जडं उशन्ति इच्छन्ति भेदिभिः परस्पर व्यावृत्तैः समानाधिकरणैः गुणैः चित्त्या सह वित्थाने सुरतक्रमात् चित्तवृत्ति निरोधक्रमात् अपोह्यते अर्थात निरस्यते यद्गुणैः स्फुरदपोह्यते अपोह्यते अपोह अत्र परित्यागे निरसने अर्थे स्वीकृतम् अपोह्यते क्रमात् सा चित् तदाकृति निराकृतिः स्वतो ये स्वयं स्वसंविदाकारा या चित् वर्तते स्वतो भाति सा असौ त्वमेव अर्थात स्वतः इति उपनिषदोक्त सुकृतवहातोऽयमात्मा यद्वा इत्यादि निविशदा इत्यादि वचोभिः उपनिषत्सु या संविदाकारा चित्शक्तिः प्रतिपादिता सा एव भगवत्याः स्वरूपं तदेव भगवत्याः पारमार्थिकं रूपम् इति अस्य व्याख्यानं श्वः विचारयिष्यामः। ओम नमो अहं पदार्थाय लोकानां रूपाय शिवाय परमात्मा। ओम नमः शिवाय सततं पद्यकृत्य विदायिने चिदानंद घन स्वात्म नारायण दिवाकर बाबा जी स्वामी चरण। अत्रैव सन्ति किं ये बालकाः ऋषभ शर्मा इत्यादयः? अत्तर तु न सन्ति स्वामी चरण।